कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवं कियत्पर्यन्तम् अभवत् भो? इति सुक्तान्तात् कः? इति सुक्तान्तात् कः अभवत् खलु? पूर्णम्? आम्। अस्तु। उषाचरति इति औषिकः इत्यादिकम् अभवत्। रैट्। तर्हि अग्रे किं सूत्रं? क्षीराढ्ढन्य। क्षीराढ्ढन्य इति सूत्रं। क्षीराढ्ढन्य। क्षीराढ्ढन्य इत्यत्र पदच्छेदः क्षीरात् ढन्य इति पदच्छेदः। क्षीरात् ढन्य इति पदच्छेदः। ठन्य प्रत्यय विधेयांशः ठन्य। विधेयांशः ठन्य। संस्कृतं भक्षाः संस्कृतं भक्षाः इति तत्र अनुवृत्ति। तत्र इति अनुवृत्ति। तत्र इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वं तत्र तस्य सर्वस्य पुनः एतत् अधिकारः। तत्र संस्कृतार्थे क्षीरात् क्षीरे संस्कृता यवागु इति अर्थः इति उक्तम्। क्षीरे तत्र सप्तम्यर्थक क्षीर क्षीरशब्दात् क्षीर प्रातिपदिक क्षीरशब्दात् संस्कृते अर्थे ठन्य प्रत्ययः स्यात् इति सूत्रात्। अत्र संस्कृतमित्येव सम्बध्यते न तु भक्षाः इति। भक्षाः इति अत्र अस्ति। किमर्थं तत्र भक्षशब्दस्य सम्बन्धः नास्ति। भक्ष इति तत्र भक्षशब्दस्य तत्र किञ्चित् एवम् अस्ति। तर्हि यवागु तु भक्ष्यं नास्ति वा इति विषयः। भक्ष इति शब्दस्य अत्र एवमस्ति यत् खादति तदस्ति भक्ष। भक्षशब्दस्य अर्थः पचाम्यन्नं चतुर्विधम् इति अस्ति खलु। पचाम्यन्नं चतुर्विधं भक्ष्यमस्ति। खाद्यं, पेयं, लेह्यं, चूष्यम् इति अस्ति। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रये प्राणापानसमावेन पचाम्यन्नं चतुर्विधम् इति अस्ति तत्र। तर्हि तत्र भक्षशब्दः अत्र खाद्यम् इत्यर्थे प्रयुक्तः। यवागु इत्युक्ते किमस्ति? यवागु इत्युक्ते सूप्। यदा सूप् वा अथवा यवागु इत्युक्ते दुग्धान्नं। यदा वयं पायसम् इति वदामः खलु, पायसमिव तत्र दुग्धं स्थापयित्वा ओदने दुग्धं स्थापयित्वा पायसमिव करोति तद् वस्तुतः यवागु। यवागु इति मराठी भाषायां कोऽपि शब्दः अस्ति। पेस् पेस् इति किमपि कोऽपि शब्दः अस्ति। हल्वा हल्वा अपि यवागु। न हल्वा नास्ति। हल्वा नास्ति। पेयं पूर्णोपयुज्य चमसेन यत् खादति तत् पेयमस्ति। पेयमस्ति। पेयम् एकया दृष्ट्या भक्ष्यं नास्ति। यदा यवागु इति यदा ओदने जलं स्थापयति तस्य जलं न निष्कासयति तत् जलयुक्तं भवति तर्हि यवागु भवति। तथवा दुग्धेपि कर्तुं शक्नोति। दुग्धे ओदनं स्थापयित्वा करोति चेदपि यवागु भवति। खीर बोलते हैं ना? खीर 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 सदृश पायसम् इत्युच्यते। पायसम् इत्यपि उच्यते। तद् मधुरं भवति चेत् पायसं भवति। किञ्चित् लवणयुक्तं भवति चेत् यवागु भवति। अत्र संस्कृतमित्येव सम्बध्यते न तु भक्षा इति। तेन कारणेन भक्षा इति अत्र अनुवृत्तिः नास्ति। पेयमपि चलति इत्यर्थः।
पेयमपि चलति इत्यर्थः पेयमपि भवति कारणं तत्र यवागु इति पेयमस्ति भक्ष्यं नास्ति तर्हि भक्ष्यशब्दस्य कः अर्थः स्वीकरणीयः खाद्यम् इति अर्थः स्वीकरणीयः खाद्यं यद् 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 किं वदति चर्वणं कृत्वा खादति यद् चर्वणं कृत्वा खादति तद् भक्ष्यम् इति अर्थः अत्र विवक्षितः खाद्यम् अन्यत् पेयम् तर्हि यवागु इति पेयमिति अत्र सामान्य व्यवहारे तु भक्ष्यम् इत्युक्ते सर्वं भक्ष्यं यत्किमपि खादितुं योग्यमस्ति तत्सर्वं भक्ष्यमित्येव वयं व्यवहारं कुर्मः न भिन्नं तर्हि क्षीरशब्दः क्षीरे संस्कृता यवागु क्षीरे संस्कृता यवागु इत्यर्थे क्षीरशब्दात् ठञ् प्रत्ययः ञकारः इ तर्हि किं भवति क्षीरे संस्कृता क्षीरा ठ ठ प्रत्ययस्य स्थाने ए आदेशः क्षीर एय आदिवृद्धि यस्येति च इति अकारलोपः तर्हि क्षैर एय क्षैरेय स्त्रीलिङ्गशब्दः अस्ति यवागु तेन कारणेन अत्र क्षैरेयी इति स्त्रीलिङ्गशब्दः नीपु प्रत्ययः टिट्ठाणञ् नीपु प्रत्ययः ईकारः भवति नीपु प्रत्ययः ईकारः तर्हि प्रथमं क्षीर ठञ् ञकारः इत् ठ इत्यस्य स्थाने एय आदेशः तर्हि क्षीर एय आदिवृद्धि क्षैर एय यस्येति च इति रेफोत्तर अकारस्य लोपः तर्हि क्षैर एय क्षैरेय इति प्रातिपदिकम् तस्य स्त्रीत्वविवक्षायां कारण यवागु इति शब्दः स्त्रीलिङ्गशब्दः स्त्रीत्वविवक्षायां किं भवति नीपु प्रत्ययः टिट्ठाणं द्वय सद्दग्नच् मात्रच् तयप ठक् ठक् तञ् तञ् भवति तर्हि नीपु भवति तर्हि किं भवति क्षैरेय इ पुनः अकारलोपः क्षैरेय इ क्षैरेयी इति रूपं क्षैरेयी इति रूपम् सा अस्मिन् पौर्णमासीति अग्रिमं सूत्रम् सा अस्मिन् पौर्णमासीति ता अस्मिन् पौर्णमासी इति पदच्छेदः सा अस्मिन् पौर्णमासी इति चतुष्पदं सूत्रम् तथिताः ज्ञाप्रातिपदिकाद् प्रत्ययः परश्च एतेषाम् अधिकारः तत्र सूत्रे इति शब्दः अस्ति इति शब्दात् किं स्वीकर्तव्यम् इति शब्दात् संज्ञायाम् इत्यर्थः लभ्यते इति अस्ति इति शब्दात् ता पौर्णमासी तत्र मनोरमं पश्यामः पश्यतु तत्र इति संस्कृतं भक्षाः इति च निवृत्तं सार्थः समाप्तः सा पौर्णमसी अस्मिन् इत्यर्थे अर्थात् सा पौर्णमसी अस्मिन् नक्षत्रे इत्यर्थे प्रथमान्तात् प्रत्ययः स्यात् इत्यर्थः इति शब्दात् संज्ञायाम् इति लभ्यते इति वाक्यम् एतच्च भाष्ये स्थितं तद् वाक्यं कुतः स्वीकृतम् अस्ति तद् महाभाष्यात् स्वीकृतम् अस्ति किम् अत्र सूत्रे इति शब्दः इति शब्दात् अयं प्रयोगः संज्ञार्थे भवति इति अर्थः संज्ञायां नाम संज्ञायाम् इति शब्दात् संज्ञायाम् इति लभ्यते पुनः किमस्ति
अन्यत् किमपि नास्ति। पुष्येण युक्ता पौषी, तत्र सूत्रार्थं पश्यामः। सूत्रार्थस्य विवरणं किञ्चित् द्रष्टव्यं भवति। सूत्रार्थः एवं भवति, प्रथमा समर्थ पौर्णमसी विशेषवाची प्रातिपदिकम्, तत्र प्रातिपदिकात् तत्र अधिकरणार्थे तत्र भवति अण् प्रत्ययः भवति। अत्र अण् प्रत्ययः भवति। अण् प्रत्यय विधेयांशः अण् प्रत्ययः, विधेयांशः अण्। पौर्णमास्यां पौर्णमसी अस्मिन् इति पौषो मासः, पौषो मासः। पौर्णमसी तत्र अस्ति विग्रहवाक्यं पश्यतु। पौषः मासः, पौषः मासः इति अस्ति। पौषमासः, पौषी पौर्णमासी अस्मिन्। चैत्रः मासः, पौषः मासः। तत्र वस्तुतः उभयतापि मासस्य गणना अस्ति। कुत्रचित् पौर्णमसीतः मासारम्भः भवति अग्रे, कुत्रचित् अमावास्यातः मासारम्भः भवति इति अस्ति। तद् एकैकस्य प्रदेशस्य एतदनुसारं तत्र भिन्न भिन्न एतदस्ति। अस्तु, तर्हि तत्र किमस्ति इदानीं पश्यामः वयं। किं पौषः मासः इति, पौषी पौर्णमासी अस्मिन् इत्यर्थे पौषः, पौषी पौर्णमसी अस्मिन् इत्यर्थे पौषी इति शब्दात् अण् प्रत्ययः, पौषी इति शब्दः तस्मात् अण् प्रत्ययः। किमपि विशिष्टं नास्ति तत्र। णकारः लुप्यते, पौषी अ इति भवति। ईकारस्य लोपः भवति यस्य इति च इति। आदिवृद्धिः तु पूर्वमेव अस्ति, तत्र पौषः इति रूपं भवति। पौषी इति शब्दस्य अर्थः अस्ति पूर्वोक्त पुष्यनक्षत्रेण युक्ता पौर्णमसी इति। तत् पूर्वम् अस्माभिः पठितमस्ति। नक्षत्रेण युक्तः कालः इति वयं पूर्वं पठितवन्तः। इदानीमेव रक्ताद्यर्थकप्रकरणस्य आरम्भसमये वयं तत् पठितवन्तः। किं नक्षत्रेण युक्तः कालः इति अर्थे पुष्यशब्दात् अण् भवति, तदनन्तरं पुनः तस्य यकारस्य लोपः भवति। एतत् सर्वं वयम् इदानीमेव गतसप्ताहे पठितवन्तः। तेन तस्य पुनः विवरणम् अहं न करिष्यामि। पौषो मासः इति उदाहरणम्। अग्रे गच्छामः। तर्हि अग्रिमं सूत्रमस्ति आग्रहायण्यश्वत्थाठक्। आग्रहायण्यश्वत्थाठक्। एकनिमेषः, किञ्चित् पदच्छेदं कर्तुं प्रयत्नं करोतु। एकनिमेषः। आग्रहायण्यश्वत्थात् ठक्। आग्रहायण्यश्वत्थात् इति एकं पदम्। आग्रहायण्यश्वत्थात् इति एकं पदम्। कोऽपि आगतः गृहे। आग्रहायण्यश्वत्थात् इति एकं पदम्। अनन्तरं ठक् इति अपरं पदम्। पदद्वयम्। पूर्वसूत्रविषये इति मनोरमायां किमस्ति, पूर्वसूत्रविषये आग्रहायणी शब्दात् अश्वत्थ शब्दात् च ठक् स्यात् इति अर्थः। पूर्वसूत्रम् इत्युक्ते किमस्ति, अत्र पूर्णमस्य अस्ति इत्यर्थे। सा तत्र कस्मिन् अर्थे उक्तं,
तत्र पूर्वमुक्तं खलु सा किमस्ति पुष्येण युक्ता इति सा अस्मिन् मासे इत्यर्थे अत्रापि स्थापनमस्ति पूर्वसूत्रे अग्रहायणी शब्दात् अश्वत्थप्रत्ययः उतः अत्र ठक् प्रत्ययः उच्यते आग्रहायणी शब्दात् अश्वत्थ शब्दात् च ठक् स्यात् इत्यर्थः पौर्णमसि विषये मासारम्भः इत्यर्थे अग्रहायणं यस्याः आग्रहायणी आग्रहायणी पौर्णमासी यस्मिन् इति आग्रहायणिकः मासः अग्रहायणिकः मासः सा अस्मिन् पौर्णमसी इत्यर्थे केभ्यः शब्देभ्यः आग्रहायण शब्दः तदनन्तरः अग्रहायणी इति अश्वत्थ इति एतेभ्यः शब्देभ्यः प्रत्ययः भवति सा अस्मिन् पौर्णमसी इत्यर्थे आग्रहायणिकः इति शब्दः अस्ति आग्रहायणी पौर्णमासी अस्मिन् मासे इत्यर्थे आग्रहायणी पौर्णमासी अस्मिन् मासे इत्यर्थे आग्रहायणी शब्दात् ठक् प्रत्ययः अग्रहायणी इति मार्गशीर्षः अग्रहायणी इति उच्यते तत्र किं भवति तर्हि ठसिकः इति इकादेशः आग्रहायण इक आग्रहायणिक इति रूपं भवति आग्रहायणिक आग्रहायणिकः मासः इत्यर्थः पुनः किमस्ति अश्वत्थमासः अश्वत्थमासः इत्युक्ते अश्विनी नक्षत्रेण युक्तः मासः अश्विनी नक्षत्रयुक्तः इति अस्ति तत्र अश्वत्थी अश्वत्थेन नक्षत्रेण युक्ता पौर्णमसी अस्मिन् मासे अश्वत्थेन नक्षत्रेण युक्ता पौर्णमसी अस्मिन् मासे अश्वत्था इति सा अस्मिन् मासे इति यस्मिन् अश्वत्थाः फलन्ति ते अश्वत्थः इति मासः अश्वत्थवृक्षः भवति खलु ते यस्मिन् समये फलन्ति फलानि भवति तस्य सः अश्वत्थमासः इति काशिकायाम् अस्ति अग्रे हायनम् अस्याः आग्रहायणी अग्रे हायनम् अस्याः शब्दार्थः अस्ति सः प्रज्ञादेः आकृतिगणत्वाद् अण् प्रज्ञादिगणे आकृतिगणमस्ति तत्र किं भवति प्रत्यागतः शब्दः आग्रहायणी इति पूर्वपदा संज्ञाया इति तत्र नकारस्य आयन शब्दस्य नकारस्य णत्वं तेन आग्रहायणी इति शब्दः आगतः तस्य शब्दस्य व्युत्पत्ति तत्र दर्शितम् अग्रे आयनम् अस्याः इति आग्रहायणी प्रत्यादिगणपठितशब्दः तस्मात् अण् प्रत्ययः अग्रहायणम् इति आदिवृद्धि आग्रहायणं पुनः तस्य नकारस्य पूर्ववदा संज्ञायाम् अगः इति सूत्रं तेन सूत्रेण णत्वं भवति आग्रहायणी इति शब्दः आग्रहायणी पौर्णमसी अस्मिन् इति आग्रहायणी
कार्तिको मासः अश्वत्थेन युक्ता पौर्णमसी अश्वत्थः निपातनात् पौर्णमास्यामपि युक्त आश्वत्थिकः इति। तत्र अश्वत्थशब्दः अश्वत्थशब्दात् किं भवति अश्विनी अण् इति तत्र अस्ति पूर्वशब्दात् तदिदानीम् अस्माकं प्रक्रिया तु अश्वत्थशब्दात् करणीयं भवति अश्वत्थ ठक् अश्वत्थ ठक् तत्र अश्वत्थालु ठक् तस्य किं भवति इकादेशः आश्वत्थिकः इति भवति आश्वत्थिकः इति भवति भाषा फाल्गुनी श्रवण कार्तिकी चैत्रीभ्यः इति विभक्ति विभाषा फाल्गुनी श्रवण कार्तिकी चैत्रीभ्यः इति सूत्रम् अग्रे विकल्पेन अनुविद्यते अनेन सूत्रेण पदच्छेदः विभाषा फाल्गुनी श्रवण कार्तिकी चैत्रीभ्यः इति पदच्छेदः अनुवृत्तिः सा अस्मिन् पौर्णमसी इति अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति तत्र अधिकारः एभ्यः ठक् वा स्यात् पक्षे अर्थात् वैकल्पिक विधि विकल्प विधि अस्ति ठक् प्रत्ययः अपि विधीयते अनन्तरं यदि विकल्पेन ठक् प्रत्यय अभाव पक्षे अण् प्रत्ययः अपि भवति तेन विभक्तं भवति तत्र फाल्गुनिकः फाल्गुनः श्रावणिकः श्रावणः कार्तिकिकः कार्तिकः चैत्रिकः चैत्रः इति चत्वारः शब्दाः एकैकं फाल्गुनिकः मासः फाल्गुनिकः मासः इति अस्ति फाल्गुनिकः मासः इत्यस्य फाल्गुनी नक्षत्रेण युक्ता फाल्गुनी पौर्णमासी अस्मिन् मासे फाल्गुनी पौर्णमासी अस्मिन् मासे इत्यर्थे फाल्गुनी इति शब्दात् ठक् प्रत्ययः फाल्गुनी इति शब्दात् ठक् प्रत्ययः ठकारस्य स्थाने इक आदेशः फाल्गुनी इक फाल्गुनी इक यस्य दिच इति कारलोपः फाल्गुनिकः अण् प्रत्यये तु किं भवति फाल्गुनी अण् अण् प्रत्ययः ठक् प्रत्ययः नास्ति चेत् अण् प्रत्ययः अण् प्रत्ययः भवति चेत् फाल्गुनी अण् तर्हि फाल्गुनी आ फाल्गुनः फाल्गुनी आ तत्रापि यस्य इति च इति अकारलोपः भवति फाल्गुनी फाल्गुन आ फाल्गुन सुप्रत्ययरूपे तत्र श्रावणिकः इति शब्दः अस्ति
श्रावणः इति शब्दः अस्ति। श्रवणा पौर्णमसी अस्मिन् मासे इति श्रवणा पौर्णमसी अस्मिन् मासे इत्यर्थे प्रत्यये तु श्रावणिकः मूलशब्दः श्रवण श्रवणशब्दात् ठक् प्रत्ययः भवति श्रावणिकः क्रियापूर्ववत् श्रवणशब्दात् अण् प्रत्ययः भवति चेत् श्रवणः इति रूपद्वयम्। कार्तिकी पौर्णमसी अस्मिन् मासे कार्तिकी पौर्णमसी अस्मिन् मासे इत्यर्थे कार्तिकी पौर्णमसी अस्मिन् मासे इत्यर्थे कार्तिकी इति शब्दः कार्तिकी शब्दात् ठक् प्रत्ययः कार्तिकी शब्दात् ठक् प्रत्ययः तर्हि किं रूपं भवति कार्तिकः इति कार्तिकः। अन्यथा अण् प्रत्यये तु अण् प्रत्यय एकनिमेषः किमस्ति तत्र अग्रिमः शब्दः तत्र किमस्ति चैत्रिकः चैत्रः इति शब्दद्वयं चैत्रिकः चैत्रः तत्र तत्र चैत्री पौर्णमसी अस्मिन् मासे इत्यर्थे ठक् प्रत्ययः भवति चेत् चैत्रिकः यदि अण् प्रत्ययः भवति चेत् चैत्रः इति तत्र रूपद्वयमस्ति। अग्रिमं सूत्रं सा अस्य देवता इति अग्रिमं सूत्रं सा अस्य अत्र भिन्नभिन्नते प्रत्ययाः भवन्ति अत्र एतस्य वैशिष्ट्यनाम यावत्पर्यन्तं वयम् अपत्याधिकारं गोत्रम् अपत्यम् इति चलन्ति स्म अत्र तथा नास्ति अत्र यथेष्ट भिन्न अर्थे प्रत्ययाः भवन्ति सा अस्य देवता इति पश्यतु सा अस्य देवता सा अस्य देवता इति त्रिपदं सूत्रं तत्र समर्थानां प्रथमाद्वा इति अत्र भवति तद्धिताः इति भवति न्याप्रातिपदिकात् इति भवति प्रत्ययः इति भवति प्रश्नः इति भवति। तर्हि अग्रे सा अस्य देवा अस्मिन् अर्थे प्रथमान्तात् अनादयः स्युः इत्यर्थः। कस्मिन् अर्थे अनादयः भवन्ति